ॐ अथ श्रीविष्णुसूक्तम् ॐ विष्णोर्नुकं वीर्यानिप्रवोचं यः पार्थिवानि विममे रजागुंसि यो अस्कभायदुत्तरगुंसधस्थं विचक्रमाणस्त्रेधोरुगायो विष्णोरराटमसि विष्णोः पृष्टमसि विष्णोस्नेत्रे ए स्थो विष्णोस्योरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे तदस्य प्रियमभिपाथो अस्यां नरो यत्र देवयवो मदन्ति उरुक्रमस्य स हि बन्धुरित्था पदे परमे मध्ववत्सः प्रतद्विष्णुस्तवते वीर्याय मृगो न भे मः त्रिषु विक्रमणेषु आध्यक्ष यंते भवा भवा नाने आ, परो मात्रया तनवा व्रदाना नते महित्व मन वश्नो वंदे उभेते विद्या राजसिप्रथिव्या दे विष्णो देवत्वम् परमास्य विथे वैचक्रमे प्रथिवे मेष क्षेत्रय विष्णुर्मनुषेद सस्यन् ध्रुवासो अस्य केरयो जना सह उरुक्षितिगं सुजनि माचकार त्रिर्देव पृथिवी मेष प्रविष्णुरस्तु तव स्ववियान् त्वे शह्यस्य स्थविरस्य नाम अतो देवा अवन्तु नो यतो विष्णुर्विचक्रमे पृथिव्याः सप्तधामभिः इदं विष्णुर्विचक्रमे धा निदधे पदं समूढमस्य पागुंसुरे त्रीणिपदविचक्रमे विष्णुर्गोपा अदा आभ्यः ततो धर्माणि धारयन् विष्णुकर्माणि पश्यत यतो व्रतानि पस्पशे इन्द्रस्य युज्यः सखा तद्विष्णोः परमं पदगं सदा पश्यन्ति सूरयः दिवेव चक्षुराततं तद्विप्रासो विप विपन्यवो जाग्रवान्सः समिन्धते विष्णोर्यत्परमं पदम्

रि ओम्